ನಮಸ್ತೆ ಸ್ನೇಹಿತರೆ ಋಣ ವಿಮೋಚನಾ ಗಣಪತಿ ಸ್ತೋತ್ರಂ स्मरामि देवदेवेशं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं वक्रतुण्डं महाबलं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं वक्रतुण्डं महाबलम् षडाक्षरं कृपासिन्धु सिन्दु षडाक्षरं कृपा नमामि ऋणामुक्तये नमामि ऋणामुक्तये नमामि ऋणामुक्तये एकाक्षरं एकदन्तम् एकाक्षर एकं ब्रं हसनातनम् एकाक्षरं हेकदन्तम् एकं ब्रं हसनातनम् एकमेवा च एकमेवाद्वितीयं च नमामि ऋणामुक्तये नमा सत्त्वं महाबलं महाविघ्नहरं शम्बो महाविघ्नहरं शम्भो नमामि ऋण नमामि ऋण कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णगन्दानुलेपनं कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च कृष्णसर्पोपवीतं च नमामिरुणा

न्दानुलेपनं रक्तपोष्टप्रियं देवं रक्तपुष्पप्रियं देवं नमामि ऋणामुक्तये नमामि ऋण पीतगन्दानुलेपनं पीतगन्दानुलेपनं पीताम्बरं पीतवर्णं पीताम्बरं पीतवर्णं पीता गन्दानुलेपनं पीतपुष्पप्रियं देवं पीतपुष्पप्रियं देवं नम धूम्रगन्धानुलेपनं धूम्रगन्धानुलेपनं ओ मधुम प्रियम् देवम् ॐ मधुम पालनेत्रं पालचन्द्रं पालनेत्रं पालचन्द्रम् पाशांकुशदरं विभुं पाशांकुशदरं विभुं पालनेत्रं पालचन्द्रं पाशांकुशदरं विभु अमरालं कृतं देवं नमामि ऋणमुक्तये नमामि ऋण मक्तये नमा इदं तृणं हरं स्तोत्रम् इदं तृणं स्तोत्रं सन्ध्यायां यः सन्ध्यायाम्यपटे नर षण्मासाभ्यन्तरेणैव षण्मासाभ्यन्तरेणैव ऋणा भविष्यति ऋणा मुक्तो भविष्यति इति ऋणवि ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು